ओम गुरवे नमः। जय हरी विठ्ठल, जय हरी विठ्ठल। सर्वेभ्यः नमो नमः। श्रोतारः, अधुना भक्तस्य भक्तियाचना पूर्णां वारकरीणां देवस्य विठ्ठलस्य स्तुतियुक्ताम् आरतीं प्रस्तौमि। विठ्ठलस्य आरतीः। विष्णोः अवतारः वारकरी देवस्त्वं, ते दर्शनमात्रेण लभते कृपाप्रसादं। जय जय विठ्ठल, वन्दे पाण्डुरङ्गं, साधयिते त्वयि देहि त्वं सङ्गं। जय देव जय देव, जय जय विठ्ठल, वन्दे पाण्डुरङ्गं, साधयिते त्वयि देहि त्वं सङ्गं। जय देव जय देव। दीनदयालो भक्तेष्ठ कल्पद्रुमस्त्वं, कण्ठे कौस्तुभमणिः कृष्णवर्णस्त्वं। कटिकरौ स्थित्वा इष्टिकातिष्ठनं, पुण्डलीकभक्तये सम्मानप्रदानं। जय देव जय देव, जय जय विठ्ठल, वन्दे पाण्डुरङ्गं, साधयिते त्वयि देहि त्वं सङ्गं। जय देव जय देव। धन्या चन्द्रभागा ते चरणौ स्पर्शति, वामाङ्गे रखुमायि सदैव हर्षति। समदृष्टिं प्रस्थाप्य पण्ढर्यां वससि, भक्तमनः तुष्यत्वं परब्रह्मसि। जय देव जय देव, जय जय विठ्ठल, वन्दे पाण्डुरङ्गं, साधयिते त्वयि देहि त्वं सङ्गं। जय देव जय देव। विष्णोः अवतारः वारकरी देवस्त्वं, ते दर्शनमात्रेण लभते कृपाप्रसादं। जय जय विठ्ठल, वन्दे पाण्डुरङ्गं, साधयिते त्वयि देहि त्वं सङ्गं। जय देव जय देव, जय जय विठ्ठल, वन्दे पाण्डुरङ्गं, साधयिते त्वयि देहि त्वं सङ्गं। जय देव जय देव। धन्यवादाः।